గణేష్ నవరాత్రుల సందర్భంగా కొన్ని వెరైటీ వినాయకుడి విగ్రహాలు కనిపించాయి. ఆ వెరైటీ ఏంటంటే ఈ విగ్రహాలు కదులుతాయన్నమాట. ప్రకాశం జిల్లా కనిగిరి పట్టణంలోని బోయపాలెంలో ఈ కదిలే వినాయకుడిని తయారు చేశారు. గణేష్ విగ్రహానికి వెనుక వైపు సుదర్శన చక్రం తిరుగుతూ ఆకట్టుకుంటూ ఉండగా ఆశీస్సులు ఇస్తున్నట్లు వినాయకుడి చేయి కదులుతూ ఉంది. విగ్రహానికి కుడివైపేమో గుండెలను చీలుస్తూ సీతారాముల విగ్రహాలను చూపిస్తాడు హనుమంతుడు. ఈ శ్రీరాముడితో విగ్రహాలతో కూడిన గణేశుడు అందరినీ ఆకర్షిస్తూ ఉన్నాడు. మరి ఈ భారీ గణేశుడి విలువెంతనుకున్నారు? అక్షరాల 4 లక్షల రూపాయలు. 22 అడుగుల భారీ విగ్రహాన్ని ప్రతిష్ఠించారు. ఈ విగ్రహం అందరినీ ఆకట్టుకుంటుంది. अक्षतां समर्पण हरिद्राजून कुंकुमाविलेपनं गन्धद्भरं दुरादर्शनं तुष्टां ईश्वरी सर्वभूतानां तामि प्रवे श्रीगन्धं समर्पण हरिद्राजून कुंकुमाविलेपनं समर्पण पुष्पैः पूजयामि सुमुखनागमनालम्बरं विघ्नविनायकं धूमकेतनं पाशं वक्रतुण्ड हेरमस्मन्द्रविदं महागन्धनकरचर्पादयकं गुरुमुजापौर्णकुञ्जहेरमरणलम्बरं गणनारोदं सूलकण्डं पादनासमगयोक्तरक्तनं विघ्नत्रयं शिल्पकर्णकनं सर्वाङ्गामजवक्रतुण्ड महाकायकोटिसूर्यसमप्रभनिरुग्नं कुर्मैदेव सर्वकार्ये सर्वदा गणानान्त्वागणपति कुम्भाङ्गं वस्त्रवस्त्रं ज्येष्ठायं ब्रह्मणां ब्रह्मस्पदान् श्रुण्वन्नोदिविशेषं महागणपतये नमः। ओम विनायकाय नमः विघ्नराजाय नमः गौरपुत्राय नमः स्कन्धाग्रहाय नमः दक्षिणाध्यक्षाय नमः शुद्धाय नमः बुद्धिप्रियाय नमः शान्ताय नमः ब्रह्मचारिणाय नमः दैवाधिराय नमः गुणस्थाय नमः भक्तविघ्नविनाशाय चतुर्वाय नक्षत्राय नमः इन्द्रसिद्धाय मानवराय सर्वसिद्धाय सर्वात्मनाय सृष्टिकर्ताय नमः देवादाय नमः अनेकसिद्धाय सिद्धाय सिद्धास्य समस्तनं बीजपुर फलदाय वरदाय नमः शासनं किरणलम्बरं शुभगणं हरे नमः ब्रह्मनित्याय कालाय नमः ग्रावदिने कामिने नमः सोमसुरावमोचनं बालांसुराय चन्द्रनामं रामचन्द्राय रञ्जनाय कौलसुमं सज्जनामित्रेण इनदायदायनं दान्तनादामरं श्रीधनाय नमः सुदरकुला वेद्रेण जटलेन कल्कलवाय चन्द्रसुसुब्रह्मण्य सोमेन भक्तं दीरणाय ग्रहवाय अब हम यार समर्पयामि पादं समर्पयामि आज विनवाचनं शुद्ध कृष्णान् समर्पयामि वस्त्रे घृताक्षतान् समर्पयामि यज्ञपवित्रते अक्षतान् समर्पयामि हरिद्राजून कुंकुमाविलेपनं गन्धद्भरं दुरादर्शनं तुष्टां ईश्वरी सर्वभूतानां तामि प्रवे श्रीगन्धं समर्पयामि हरिद्राजून कुंकुमाविलेपनं समर्पयामि पुष्पैः पूजयामि सुमुखनागमनालम्बरं विघ्नविनायकं धूमकेतनं पाशं वक्रतुण्ड हेरमस्मन्द्रविदं महागन्धनकरचर्पादयकं गुरुमुजापौर्णकुञ्जहेरमरणलम्बरं गणनारोदं सूलकण्डं पादनासमगयोक्तरक्तनं विघ्नत्रयं शिल्पकर्णकनं सर्वाङ्गामजवक्रतुण्ड महाकायकोटिसूर्यसमप्रभनिरुग्नं कुर्मैदेव सर्वकार्ये सर्वदा गणानान्त्वागणपति कुम्भाङ्गं वस्त्रवस्त्रं ज्येष्ठायं ब्रह्मणां ब्रह्मस्पदान् श्रुण्वन्नोदिविशेषं महागणपतये नमः। ओम विनायकाय नमः विघ्नराजाय नमः गौरपुत्राय नमः स्कन्धाग्रहाय नमः दक्षिणाध्यक्षाय नमः शुद्धाय नमः बुद्धिप्रियाय नमः शान्ताय नमः ब्रह्मचारिणाय नमः दैवाधिराय नमः गुणस्थाय नमः भक्तविघ्नविनाशाय चतुर्वाय नक्षत्राय नमः इन्द्रसिद्धाय मानवराय सर्वसिद्धाय सर्वात्मनाय सृष्टिकर्ताय नमः देवादाय नमः अनेकसिद्धाय सिद्धाय सिद्धास्य समस्तनं बीजपुर फलदाय वरदाय नमः शासनं किरणलम्बरं शुभगणं हरे नमः ब्रह्मनित्याय कालाय नमः ग्रावदिने कामिने नमः सोमसुरावमोचनं बालांसुराय चन्द्रनामं रामचन्द्राय रञ्जनाय कौलसुमं सज्जनामित्रेण इनदायदायनं दान्तनादामरं श्रीधनाय नमः सुदरकुला वेद्रेण जटलेन कल्कलवाय चन्द्रसुसुब्रह्मण्य सोमेन भक्तं दीरणाय ग्रहवाय सिद्धिदेकं दुर्वाग्लिपनं सुधाकरेण विधेयन्मोनागरयेकं सूलकण्डेन परस्मै नमः सूलतण्डेन जितमाय विग्रहाय समस्तदेवताय नमः वायुने नमः मुष्पाय नमः प्रसन्नात्मने नमः विघ्नेश्वर समस्तोत्रशतनामार्चनं समर्पं धूपमाग्रापयामि दीपं दर्शयामि धूपदीपानन्तरं